ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 4 श्लोक 12। आस्थितः अथ आस्थितः अथ आस्थितः अथ आस्थितोऽथ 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 महरालये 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 आस्थितोऽथ महरालये आस्थितोऽथ महरालये यदा यदा शेषवक्त्रदहन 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 उष्मणा आर्ध्यते उष्मणा आर्ध्यते उष्मणा आर्ध्यते शेषवक्त्रदहन उष्मणा आर्ध्यते शेषवक्त्रदहन उष्मणा आर्ध्यते शेषवक्त्रदहन उष्मणा आर्ध्यते शेषवक्त्रदहनोष्मणार्ध्यते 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 आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते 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 भवत् उपाश्रयः भवत् उपाश्रयः भवत् उपाश्रयः भवदुपाश्रयः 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 तदा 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 ईयते भवदुपाश्रयस्तदा ईयते भवदुपाश्रयस्तदा ईयते भवदुपाश्रयस्तदा वेधसः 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 पदम् अतः पदम् अतः पदम् अतः पदमतः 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 पुरा एव वा पुरा एव वा पुरा एव वा पुरैव वा पुरैव वा पुरैव वा वेधसः पदमतः पुरैव वा वेधसः पदमतः पुरैव वा वेधसः पदमतः पुरैव वा ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा।